येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नो व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धूता गिरः विमलैः शब्दवारिभिः नमश्चाज्ञानजं विद्वन् तस्मै पाणिनये नमः। श्रूयते वा? अण्णा रोबोटिक् वाइस् अस्ति। इदानीं अण्णा इदानीमपि तथा एव अस्ति। इदानीं श्रूयते वा? आम् अण्णा श्रूयते। विहान श्रूयते वा? आम् अण्णा श्रूयते। सम्यक् श्रूयते वा? आम् अण्णा श्रूयते। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः स्वागतम्। अष्टाध्यायी पारायणाभ्यासः चतुर्थाध्यायः इति प्रकल्पं प्रति स्वागतं व्याहरामि। Now we will start with the revision. चतुर्थाध्याये तृतीयः पादः। Hope my screen is visible. Those who would like to chant, kindly raise your hand. श्यामला राजीव। नमस्ते महोदय। नमस्ते। अथ पाणिनीय सूत्रपाठे चतुर्थाध्याये तृतीय पादः। We will start from 81. हेतु मनुष्येभ्योऽन्यतरस्यां रूप्यः मयच्च प्रभवति विदूरान्यः तद्गच्छति कुत्र तद्गच्छति पथिदूतयोः अभिनिष्क्रामति द्वारम् अधिकृत्य कृते ग्रन्थे समबन्धन्वेन्द्रजननादिभ्यश्च सोऽस्य निवासः अभिजनश्च जीविभ्यश्च पर्वते षण्डिकादिभ्योऽन्यः सिन्धुतक्षशिलादिभ्योऽण्यौ वर्मति कूचवाराढ्यक्षण्यकः भक्तिः अचित्तादते
अचित् अचित्तादते शकालाठक महाराजाठै वासुदेवार्जुनाभ्याम गुण गोत्र गोत्र क्षत्रिया गोत्रक्षत्रियाख्योभ्यो बहुलं गुण गोत्रक्षत्रियाख्येभ्यो गोत्रक्षत्रियाख्येभ्यो बहुलं गुण जनपदवत् सर्वं जनपदेन समानशब्दानां बहुवचने तेन प्रोक्तं तित्तिरि अलं भगिनि अलमलं धन्यवादः महोदय धन्यवादाः स्वामिनाथ सीताराम शर्मा have you practiced Swaminatha, can you unmute? Are you there? Okay. Devavrata. Mahodaya. How much have you memorized? Not yet, Mahodaya. You have not at all started with the 4th chapter, or The third pada not started, Mahodaya. second pada you have completed, is it? Yes, Mahodaya. Okay. You can chant from 101. Okay, Mahodaya. Tena proktam tittirivaratanttu khandiko khachana kashyapa kaushikabhyam rishibhyam ninihi कालापि वैशम्पायनान्ते वासिभ्यश्च पुराणप्रोक्तेषु ब्राह्मणकल्पेषु शौनकादिभ्यश्छन्दसि कठचरकाल्लुक कलापिनोन् छगलिनोड्ढिमुक् पाराशर्य पुनः छगलिनोड्ढिनुक् पाराशर्यशिलालिभ्यां भिक्षुनटसूत्रयोः कर्मन्दकृशाश्वादिनिः can you start, Modi? तेनैकदिक तसिश्च पुरसो यच्च उपज्ञाते कृते ग्रन्थे संज्ञायां कुलालादिभ्यो वुन् क्षुद्राभ्रमरवटरपादपादन्य तस्येदं प्रथाद्यत् अलम् धन्यवादः महोदय त्रिपुरा सुंदरी भगिनी पत्राध्वर्युपरिषदश्च पत्राध्वर्युपरिषदश्च there is no dirgha there पत्राध्वर्युपरिषदश्च हलसीराठक द्वन्द्वाद् मैथुनिकयोः How do I raise my hand? गोत्रचरणाद् संघाङ्गलक्षणेष्वन्यनिन्नामन् Can I tell that again? संघाङ्गलक्षणेष्वन्यनिन्नामन्
Sanghankalakshane Shivanyangyaman Yanginyaman यनिनामन् सङ्घाङ्गलक्षणेष्वन् यनिनामन् सम्यक् वा Samik. शाकलाद्वा छन्दो गौकितक् गौक् छन्दो गौक्तिक् यागिक बहुर चनठाय न्यः न दण्डमानावानन्ते वासिषु न दण्डमानवान्ते वासिषु. न दण्डमानवानन्ते वासिषु You're telling you are telling Nadandamanavanante Vasi. It is Manavante. न दण्डमानवानन्ते वासिषु Can I tell again? न दण्डमानावान्ते वासिषु रैवतिकाधिभ्यश्च कौपिञ्जल हास्तिपधाधन् आर्तवनिकस्येकलोपश्च तस्य विकारः अवयवे च प्राणयोषधि वृक्षेभ्यः विल्वादिभ्यो न गोपघाञ्च त्रपुजतु नो शुक् औरन् अनुदात्ताधेश्च Can I tell that again? अनुदात्तादेश्च फलाशा सम्यक् धन्यवादः. धन्यवादः महोदय. हेमलता श्रीनिवासन. Sir, can you read? Yes. Yeah. अनुदातादेश्च पलाशादिभ्यो वा शम्याष्टलन् मयट्वा एतयोः भाषायाम् अभक्ष्य आच्छादनयोः नित्यं वृद्धशरादिभ्यः गोश्च पुरुषे पिष्टाच्च संख्यायां कन् व्रीहेः पुरोडाशे असंख्यायां तिलयवाभ्यां द्वयच्छन्दसि द्वयच्छन्दसि नो वर्द्रबिल्वात् तालादिभ्यो अन् जातरूपेभ्यः परिमाणे प्राणिरजतादिभ्यो अन् जितश्च प्रत्ययात् क्रीतवत् परिमाणात् उमोर्नयोर्वा एण्याडङ् गोप्यसौर्यत् द्रोश्च माने वयः फले लुक् प्लक्षादिभ्यो अन् जम्बा वा लुक् च हरितक्यादिभ्यश्च कंसीय परशव्यो यन्यौ लुक् च युष्मद् हेमन्तात् सम्भूते ग्रामाद् हेतुतेन रतात् पलाशादिभ्यो द्रोः चाष्टौ इति पाणिनीय सूत्रपाठे चतुर्थ अध्याये तृतीय पादः. हरि ओम्. उत्तमं, धन्यवादः. Sir, I have joined today only. Oh, okay. How did you get to know about the course? From this thing. I saw it in Gmail. I get messages from Gmail, so I saw in that. Oh, okay. Uttamam. Dhanyavadah. But I have not done the other parts,
I've come directly to the fourth one. That is okay. You can practice on your own. There are video recordings. You can go through them and practice. We have to only read them, sir. We have to only read them. Read in the sense you have to, best practice would be to memorize. Okay, we have to memorize. Okay. If you are unable to memorize, then at least you have to do a fluent reading. So you have to practice for either of these. You have to practice every day. Okay, sir. Thank you. Okay, thank you. धन्यवादाः. चित्रा श्रीकान्त भगिनी. Namaskaraha Mahodaya. I नमस्कारः. did not attend this whole pada, the class. I was on travel, but I'll try to recite today. Okay. I heard the recordings as well as I practiced along with their audio tool available on Ashtadhyayi app. 81 from 81 or from beginning? You can start from first sutra. First sutra. Okay. युष्मदस्मदोर् अथ पाणिनीयसूत्रपाठे चतुर्थाध्याये तृतीयः पादः युष्मदस्मदोरन्यतरस्याङ्खं च तस्मिन्नणि च युष्माकास्माकौ तव कममकावेकवचने अर्धाद्यत् परावरादमोत्तमपूर्वाच्च दिक्पूर्वपदार्थं च ग्रामजनपदैकदेशादञ्जन्यौ मध्याह्नः असाम्प्रतिके द्वीपादनुसमुद्रण्यन् कालाठन् श्राद्धे शरदः विभाषारोगातपयोः निशाप्रदोषाभ्यां च श्वशस्तुच्च सन्धिवेलाद्रुतुनक्षत्रेभ्योऽन् प्रावृषएण्यः वर्षाभ्यष्टक् छन्दसि ठञ् वसन्ताच्च हेमन्ताच्च अग्रे पठामि वा महोदय? I don't think anyone has raised the hand. You can continue. Okay. हेमन्ताच्च सर्वत्राञ्च तलोपश्च सायं चिरं प्राण्ये प्रगेव्ययेभ्यष्ट्युलौ तुच्छ विभाषा पूर्वान्नापरान्नाभ्यां तत्र जातः प्रावृषष्टप् संज्ञायां शरदो विञ् पूर्वान्नापरान्नार्द्रामूलप्रदोषावस्कराधुन् पुरान्नार्द्रामूलप्रदोषावस्कराधुन् पतः पन्त च अमावास्याया वा च सिन्ध्वपकराभ्याङ्कन् अनन्यौ च स्रविष्टा पल्गुन्यनुराधा स्वातिथिश्च पुनर्वसु हस्तविशाखाषाढा बहुलाल्लुक् तानान्तगोशालतरशाला च वत्सशालाभिजिदश्रयुक्क्षतभिषजो वा नक्षत्रेभ्यो बहुलम् कृतलब्धक्रीतकुशलाः प्रायभवः उपजानूपकर्णोपनिवेष्टक सम्भूते कोशार्धन् कालात् साधु पुष्प्यपच्च। धन्यवादः. सुब्बराव महोदय. Namaskara Mahodaya. Namaskaraः. From 41, sir. Yes. Sambhute koshadai कालात् साधु पुष्प्यत पंचमानेषु उक्ते च
आश्वयुज्यामि ग्रीष्मवसन्तादन्यतरस्यां देयं ऋणे कालाप्यश्वत्थ यवपुसाद्वन् ग्रीष्मावरसमाद्वन्माद्वी स्क्रीन थोड़ा ऊपर करना सर ग्रीष्मावरसमाद्वन्द्वी संवत्सरग्रायणेभ्यां टै च व्याहरति मृगः तदस्य सोढं तत्र भवः दिगादिभ्यो यत् शरीरावयवाच्च शिवस्त्वस्य हेडै ग्रीवाभ्योञ्च गम्भीराण्यः स्क्रीन् न दृश्यते वा? सर गम्भीराण्यः अव्ययी भावाच्च अन्तःपूर्वपदाट्टै ग्रामात् पर्यनुपूर्वात् जिह्वामूलाङ्गुलैश्च वर्गान्ताच्च अशब्दे यत्कावन्यतरस्याम् अलं महोदय, अलं नमस्कारः धन्यवादः। महोदय नमस्कारः वेङ्कटरामन् महोदय। नमस्ते महोदय। नमस्कारः। ग्रामात् पर्यनुपूर्वात् जिह्वामूलाङ्गुलेच्छः वर्गन्ताच्च अशब्दे यत्कावन्यतरस्यां कर्णललाटात् कनलङ्कारे तस्य व्याख्यान इति च व्याख्यातव्य नाम्नः बह्वचोन्तो दासात् तञ्ज क्रतु यज्ञेभ्यश्च अध्यायेष् वे वर्षे पौरोडा सपुरो दाशात् छन्दसो यदनौ द्वयधृद् द्व्यधृद् ब्राह्मणार्क प्रथमाध्वर पुरशरणनामा ख्याता टङ्कक् अनुरुगयानि दिव्यः तत आगतः ठगायस्थानेभ्यः शुण्डिकादिभ्योन् विद्यायोनि सम्बन्धेभ्यो उञ्ज ऋतष्टञ्ज पितु यच्छ गोत्रा दङ्गवत् हेतुमनुष्येभ्योऽन्यतरस्यां रूह्यः मयच्छ प्रभवति विदूराञ्चयः तद्गच्छति पति दूतयोः अभिनिष्कामति द्वारम् अधिकृत्य कृते ग्रन्थे शिशुक्रन्द यमसभ द्वन्द्वेन्द्र जननादिभ्यश्च सोऽस्य निवासः अभिजनश्च आयुध जीविभ्यश्च पर्वते षण्डिगादिभ्योऽन्यः सिन्धु तक्ष शिलादिभ्यो नौ दिशालुपुर बल्मट्टिकुच वारात् दक्षिणः भक्तिः
अचिता ददेशा काला तक महाराजा महाराजा तंज वासुदेवार्जुनाभ्याम भुन गोत्रा क्षत्रिया केभ्यो बहुलं भुञ्च जनपदिनां जनपद वत्सर्वे जनपदेन समान शब्दानां बहुवचने तेन प्रोक्तं तित्तिरि वरतन्तु खण्डितो काचन काश्यप कौशिकाभ्या ऋषिभ्यामिनिः कलापि वैषम्या ययान्ते वासिष्यक्ष पुराण प्रोक्तेषु ब्राह्मणकल्पेषु शौनकादिभ्यः छन्दसि कटचरकाल्लुक् कलापिनोन् चगलिनौ रिनुक् पाराशर्यशिलालिभ्यां दिक्षु नटसूत्रयोः कर्मन्दकृशास्वादिनिः तेनैकदिक् तसिश्च पुरस्तो यच्च उपज्ञाते कृते ग्रन्थे संज्ञायां कुलालादिभ्यो उञ् शुद्रा भ्रमर वटर पादापादञ्ज तस्येदं रथाद्यत् पत्र पूर्वादञ्ज पत्वादरुपारिषन्दश्च कलसी राटक द्वन्द्वाद् पुन वैरनैतुमिकयोः गोत्रचरणाद् उञ् संगाङ्गः लक्षणेश वन्य निन्यासा मन् शाकलाद्वा छन्दो गौटिक याज्ञिक बहुवचन तान्त्ययः न दण्डमानावान्ते वासिषु रैवतिकादिभ्यक्षः कौपीञ्जल हस्तिपदान् आतर्वणिकस्येक कलोपश्च तस्य विकारः अवयवे च प्राण्योषधि वृक्षेभ्यः बिल्वादिभ्यो कोपदाच्च रूपजनोः युषुक् ओरण्य अनुदाता देश पलाशादिभ्यो वा शम्याः श्लञ्ज मयद् वैतयोर् महोदय Can you tell that again? मयद् वैतयोर्व्यासायां The before sutra. शम्याः श्लज् Line. Shamyash line. शम्याः श्लञ्ज मयद् भाषायां भक्ष्याच्छादनयोः नित्यं वृद्धशरादिभ्यः घोषपुरिषे पिष्टाच्च संज्ञायां खन्न व्रीहे पुरोडाशे Alam Mहोदय. धन्यवादः धन्यवादाः. अखिला शेषाद्रि. नमस्ते महोदय. नमस्कारः. कुतः पठनीयं 141 तः वा कुतः? 121. रथाद्यत पत्रपूर्वादं
पत्राध्वर्युपरिषदश्च हलसीराट्ठक द्वन्द्वाद्वुन्वैरमैथुनिकयोः गोत्रचरणाद्वुन् सङ्घाङ्कलक्षणेष्वङ्ययञ्यामन् शाकलाद्वा छन्दो गौक्थिकयाज्ञिक बह्वृच नटाज्ञः न दण्डमानवान्ते वासिषु रैवतिकादिभ्यश्चः कौपिञ्जलहास्तिपदादन् आथर्वणिकस्येकलोपश्च तस्य विकारः अवयवे च प्राण्योषधिवृक्षेभ्यः बिल्वादिभ्योन् कोपधाच्च त्रपुजतो नो शुक ओरञ् अनुदात्तादेश्च पलाशादिभ्यो वा शम्याश्लङ् मयद्वैतयोर्भाषायामभक्ष्याच्छादनयोः नित्यं वृद्धशरादिभ्यः गोश्च पुरीषे पिष्टाच्च संज्ञायाङ्कन् व्रीहेः पुरोडाशे असंज्ञायान्तिलयवाभ्यां व्यचच्छन्दसि नोत्वद्वर्धबिल्वात् तालादिभ्योन् जातरूपेभ्यः परिमाणे प्राणिरजतादिभ्योऽञ् तत्प्रत्ययात् क्रीतवत् परिमाणात् उष्ट्राद्वुन् उमोर्णयोर्वा एण्याढ्यङ् गोपयसोर्यत् द्रोश्च माने वयः हलेलुक् प्लक्षादिभ्योन् जम्वा वा लुप्च हरितक्यादिभ्यश्च कंसीयपरशव्ययोर्यञौ लुक् च युष्मद्हेमन्तात् सम्भूते ग्रामात् हेतुतेन तेन रथात् पलाशादिभ्यो द्रोश्चाष्टौ इति पाणिनीयसूत्रपाठे कुत्र गतम्? चतुर्थाध्याये तृतीयः पादः। But I think you skipped. महोदय, I think you skipped a few sutras. एवं वा? Did you see the screen or your book? बुक् महोदय। There is some. Okay, you told this line. Okay. उक्तवती धन्यवादः. सर्। समयः अस्ति. अस्तु, धन्यवादाः. धन्यवादः। राघवेन्द्रराव. Namaste Mahoday. Namaste. So I have told up to 20. Should I start from start? You can continue from 21. हेमन्ताच्च सर्वत्राञ्च तलोपश्च सायं चिरं प्राह्णे प्रगे व्ययेभ्यश्च्युत्युलौतुश्च विभाषा पूर्वाह्ना पराह्नाभ्यां तत्र जातः प्रावृषष्ठप संज्ञायां शरदोऽञ् पूर्वाह्ना पराह्नार्द्रा मूलप्रदोषवस्कराद्वुन् पतः पन्थ च अमावास्यायावा अच सन्ध्विपकराभ्याङ्कन् अणन्यौ च श्रविष्ठा फल्गुन्यनुराधा स्वातितिश्य पुनर्वसु हस्तविशाखाषाढा बहुलाल्लुक स्थानान्तगोशाला खरशालाच्च वत्सशालाभिजिदश्वयुक्षतभिषजो वा नक्षत्रेभ्यो बहुलं कृतलब्धक्रीतकुशलाः प्रायभवः उपजानूपकर्णोपनिवेष्ठक सम्भूते कोशाढ्यञ् कालात् साधु पुष्प्यत्पच्यमानेषु उक्ते च अश्वयुज्यावुञ् ग्रीष्मवसन्तादन्यतरस्यां देयमृणे कालाप्यश्वत्थयवबुसाद्वुन् ग्रीष्मावरसमाद्वुञ् संवत्सराग्रहायणीभ्याण्ठञ्च व्याहरति मृगः तदस्य सोढं तत्र भवः दिगादिभ्यो यत्
शरीरावयवाच्च धृतिकुक्षिकलशिवत्स्य हेठञ् ग्रीवाभ्योञ्च गम्भीराण्यः अव्ययीभावाच्च अन्तःपूर्वपदार्थञ् ग्रामात् धन्यवादः धन्यवादः सम्यक् उक्तं नेक्स्ट् सम्पूर्णं भगिनि नमस्कार महोदय ग्रामात् पर्यन् उपूर्वात् जिह्वा मूलाङ्गुलेच्छः वर्गान्ताच्च अशब्दे यत् का वन्यतरस्यां कर्णललाटात् कणलङ्कारे तस्य व्याख्यान्यति च व्याख्यातव्यनाम्नः बह्वच्छो अन्तोदाट्टङ् कृत यज्ञेभ्यश्च अव्ययायेष्वे वर्षेखे पौरोडाशरात् छन्दसो यदनौ द्वैच the day itself I did the mistake no द्वैच zrud pru brahanyak anyak प्रथमाद्वर पुरश्च चरणानाम् आख्यादाटुक् अनुर्गयना भगिनी महोदय मया नोक्तम् अन्येन उक्तम् अस्तु अनुर्गयनादिभ्यः तद आगतः तखायस्थानेभ्यः शुण्डिकादिभ्यो विद्यायोनिसम्बद्धेभ्यो ऋतष्टङ् पितुर्यच्छ गोत्रादङ्कवत् हेतु मनुष्येभ्यो अन्यतरस्यां रूप्यः धन्यवादः महोदय गीता कृष्णमूर्ति भगिनी हरि ओम् महोदय कुतः महोदय एकाशीति विदुराज्ञय बाप्रे अगेन दिस विदुराज्ञयः करेक्ट एकाशीति 81 एकाशी कुत्र oh that is not 81 okay what is that not visible mother your come hetu manushya no it is not visible here mother you'll have to go a bit down no wait 84 is my screen visible on the screen from 84 it is visible mahoday is it now it is hetu manushya isn't that correct now it is visible Shri Gurubhyo Namaha हेतु मनुष्येभ्यो हेतु मनुष्येभ्योऽन्यतरस्यां रूप्यः मयच्च प्रभवति विदुराज्ञयः तद्गच्छति पथिदूतयोः अभिनिष्क्रामति द्वारं right then अधिकृत्य कृते ग्रन्थे किंचित उपरि महोदय कृपया शिशुक्रन्द यम सभद्वन्द्वेन्द्र जननादिभ्यश्च सोऽस्य निवासः अभिजनश्च आयुधजीविभ्यश्च आयुधजीविभ्यश्च प्रवर्तते षण्डिकादिभ्योऽन्यः सिन्धुतक्षशिलादिभ्योऽन्यौ
तदीशलातुर तूदीशलातुर क्षम्यता तूदीशलातुरवर्मति कूच वाराढक्षण्डज्ञयकः. Why did Pani write like this? Bhakti अचित्ताददेश कालाठक महाराजा ठैं वासुदेवार्जुनाभ्यां उन गोत्र क्षत्रियाख्येभ्यो बहुलम उई जनपदिनां जनपदवत् सर्वं जनपदेन समान शब्दानां बहुवचने तेन प्रोक्तम तित्तिरि वरतन्तुखण्डिको काक्षण it's not तित्तिरि वरतन्तुखण्डिको काक्षण काश्यप कौशिकाभ्यां ऋषिभ्यां निनिः कलापि वैशम्पायनान्ते वासिभ्यश्च पुराण प्रोक्तेषु ब्राह्मण कल्पेषु शौनकादिभ्यश्छन्दसि it's gone. Where is that? It's gone. Kathacharakaalluk Kalapinone Chagalino Dinuk Parasharya Shilalibhyam Bhikshuna Tasutrayo Bhikshu. How do I split this, Mahoday? Bhikshu Nata Sutrayo. Bhikshu Nata Sutrayo, because it's not rhythmic when I split it differently. So I didn't feel it all right. Karmanda Krishashwadinihi Tenaikadik Tasisha Uraso Yacha Upajnate Krite Granthe Sanyayam Kulaladibhyo Ui Shudra Brahmara Vatarapadapadain Tasyedam Sthadyut. Mahoday, how do you say this? Nya, this is padanya or padanja. How do you pronounce that word? Nya, how do you say that? Okay. So first see how we are pronouncing the cha, cha, ja, ja, those letters. While pronouncing cha, cha, ja, ja, what is happening? Your middle part of the tongue is touching the palate region. Upper palate. Yes, upper palate. Cha, cha, ja, ja. Similarly, the fifth letter also should be pronounced like that, including the nose. That is, that nasal sound should be added. Cha, cha, ja, ja, nya. Cha, cha, ja, ja. So, when you tell buny, buny, pada, padan. Because different people are pronouncing it in different ways, so I didn't know. I wasn't very sure. That is why, which is the correct way. Many people tend to tell it wrong, but this is how you have to tell. But I myself tell it incorrect many times. But the method to tell it is the middle part of the tongue should touch the palate region. That's it. Dhanyawad. Mahodaya, I have also a doubt. In 70th Sutra,
पौरोडाशात् पुरोडाशात् ष्ठन्. So why do we not say purodashashtan? Why the takara has not turned into shtutva sandhi, has not happened there? There's a Nisheda Sutra, right? Toshi. When Oh, takara comes toshi. with Oh, shakara, okay. it doesn't get stutva. Okay. Okay. Paurodashat, So that is an exception for the stutva. Okay, okay. Okay, Mahalaya. Dhanyavada. Dhanyavada. Anyone else who would like to chant? Kindly raise your hand. Sir, I would like to chant, sir. I don't know how to raise the hand. Okay. So first, if you want to raise the hand, go to react button. Do you see react on your Where screen? is it, Prabhuji? I see 3 dots, that's all. Click on the 3 dots. Do you see react? You are on mute. You are on mute. I can't listen to you. Can you unmute? Yeah. Yeah. Yeah, I couldn't find it, Prabhuji. 1 minute. I couldn't. Okay. It is already time. We will do the patha now. Vihanastiva. Which number? From 81 or 80? We'll do the practice tomorrow. Okay? Now we will go for the patha. Okay. Vihan. Amarnasmi. Light on the class lo kandike. Vihanastiva. Amarnasmi. हेतु मनुष्येभ्योऽन्यतरस्यां रूप्यः हेतुमनुष्येभ्योऽन्यतरस्यां रूप्यः हेतुमनुष्येभ्योऽन्यतरस्यां रूप्यः मयच्च मयच्च प्रभवति प्रभवति विदूराण्यः विदूराण्यः तद्गच्छति पथिदूतयोः अभिनिष्क्रामति द्वारम् अधिकृत्य कृते ग्रन्थे शिशुक्रन्दयमसभद्वन्द्वेन्द्रजननादिभ्यश्च सोऽस्य निवासः अभिजनश्च आयुधजीविभ्यश्च पर्वते षण्डिकादिभ्योऽन्यः सिन्धुतक्षशिलादिभ्योऽणयौ तूदीशलातुरपर्वतीकूचवाराढ्ढच्छण्ढञ्यकः
तूदीशलातुरवर्मति कूचवाराढक्षण्ढण्यकः भक्तिः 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 अचित्ताददेशकालाट्ठक् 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 महाराजाट्ठञ् महाराजाठ्ठञ् महाराजाठ्ठञ् वासुदेवार्जुनाभ्यां वुन् वासुदेवार्जुनाभ्यां वुन् वासुदेवार्जुनाभ्यां वुन् गोत्रक्षत्रियाख्येभ्यो बहुलं वुञ् गोत्रक्षत्रियाख्येभ्यो बहुलं वुन् गोत्रक्षत्रियाख्येभ्यो बहुलं वुन् जनपदिनां जनपदवत् सर्वं जनपदेन समानशब्दानां बहुवचने जनपदिनां जनपदवत् सर्वं जनपदेन समानशब्दानां बहुवचने जनपदिनां जनपदवत् सर्वं जनपदेन समानशब्दानां बहुवचने तेन प्रोक्तम् तेन प्रोक्तम् तित्तिरिवरतन्तु खण्डिको खाच्छण् तित्तिरिवरतन्तु खण्डिको खाच्छण् तित्तिरिवरतन्तु खण्डिको खाच्छण् काश्यपकौशिकाभ्यां ऋषिभ्याण्णिनिः काश्यपकौशिकाभ्यां ऋषिभ्याण्णिनिः काश्यपकौशिकाभ्यां ऋषिभ्याण्णिनिः कलापि वैशम्पायनान्ते वासिभ्यश्च कलापि वैशम्पायनान्ते वासिभ्यश्च कलापि वैशम्पायनान्ते वासिभ्यश्च पुराणप्रोक्तेषु ब्राह्मणकल्पेषु पुराणप्रोक्तेषु ब्राह्मणकल्पेषु शौनकादिभ्यश्छन्दसि शौनकादिभ्यश्छन्दसि कठचरकाल्लुक् कठचरकाल्लुक् कलापिनोण् कलापिनोण् छगलिनोढिनुक् छगलिनोढिनुक् पाराशद्यशिलालिभ्यां भिक्षुनटसूत्रयोः पाराशर्यशिलालिभ्यां भिक्षुनटसूत्रयोः कर्मन्दकृशाश्वादिनिः कर्मन्दकृशाश्वादिनिः तेनैकदिक् तसिश्च उरसो यच्च उपज्ञाते कृते ग्रन्थे संज्ञायां कुलालादिभ्यो वुञ् क्षुद्राभ्रमरवटरपादपादञ् क्षुद्राभ्रमरवटरपादपादञ् तस्येदं रथाद्यत् पत्रपूर्वादञ् पत्राध्वर्युपरिषदश्च हलसीराट्ठक् द्वन्द्वाद्वन्वैरमैथुनिकयोः गोत्रचरणाद्वुन् संघाङ्कलक्षणेष्वञ्ञामण्
सङ्घाङ्कलक्षणे श्वन्यनिङामण् शाकलात्वा शाकलाद्वा छन्दो गौथिकयात्निकबह्वृचनटान्यः छन्दो गौथिकयाज्ञिकबह्वृचनटान्यः न दण्डमाणवान्ते वासिषु न दण्डमाणवान्ते वासिषु रैवतिकादिभ्यश्चः रैवतिकादिभ्यश्चः कौपिञ्जलहास्तिपदादण् कौपिञ्जलहास्तिपदादण् आथर्वणिकस्येकलोपश्च आथर्वणिकस्येकलोपश्च तस्य विकारः अवयवे च प्राण्योषधिवृक्षेभ्यः बिल्वादिभ्योऽण् बिल्वादिभ्योऽण् कोपधाच्च त्रपुजतु नोषुक् त्रपुजतु नोषुक् ओरञ् अनुदात्तादेश्च अनुदात्तादेश्च पलाशादिभ्यो वा पलाशादिभ्यो वा शम्याश्लञ् मयड्वैतयोद्भाषायामभक्ष्याच्छादनयोः नित्यं वृद्धशरादिभ्यः गोश्चपुरीषे पिष्टाच्च संज्ञायाङ्कन् व्रीहेः पुरोडाशे असंज्ञायान्तिलयवाभ्याम् द्व्यचश्छन्दसि नोत्वद्वर्धबिल्वात् तालादिभ्योऽण् जातरूपेभ्यः परिमाणे प्राणिरजतादिभ्योऽण् ङितश्च तत्प्रत्ययात् क्रीतवत्परिमाणात् उष्ट्राद्वुन् उमोर्णयोद्वा एण्याढन् गोपयसोर्यत् द्रोश्च माने वयः फले लुक् लक्षादिभ्योऽण् जम्वावा लुक्च हरीतक्यादिभ्यश्च
कंसीयपरशप्ययो ज्ञञञौ लुक् च कंसीयपरशव्ययोर्ञञञौ लुक् च कंसीयपरशव्ययोर्ञञञौ लुक् च युष्मद्धेमन्तात् सम्भूते ग्रामाद्धेतु तेन रथात् पलाशादिभ्योत्रोश्चाष्टौ युष्मध्येमन्तात् सम्भूते ग्रामाध्येतु तेन रथात् पलाशादिभ्योद्रोश्चाष्टौ युष्मध्येमन्तात् सम्भूते ग्रामाध्येतु तेन रथात् पलाशादिभ्योद्रोश्चाष्टौ इति पाणिनीयसूत्रपाठे चतुर्थाध्याये तृतीयः पादः इति पाणिनीयसूत्रपाठे चतुर्थाध्याये तृतीयः पादः इति पाणिनीयसूत्रपाठे चतुर्थाध्याये तृतीयः पादः धन्यवादाः सर्वेभ्यः धन्यवादाः So we are nearing the end of fourth chapter. There is only one more pada left. So from tomorrow we will have the new patha, fourth pada. So within another 2 weeks we will be completing the chapter. Kindly memorize the chapter quickly so that you can take the assessment. So assessment will be within 3 weeks after the course has ended. So maybe in the last week of June or third week of June itself, you will have the assessment. The dates are not yet decided, but we will decide the dates and let you know. But kindly practice for that and prepare for that. So the assessment will have both memorization and the reading assessment. So Parayana Abhyasah, Parayana Parikshanamaphi bhavati, Smarana Pariksha api. So kindly prepare for the same. धन्यवादाः लोकाः समस्ताः सुखिनो भवन्तु येनाक्षर समाम्नाय मधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः राम राम